श्री गजेन्द्र मोक्ष स्तोत्रम्। श्री शुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्युशिक्षितम्। गजेन्द्र उवाच नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायाति बीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माश्च परस्तं प्रपद्ये स्वयं भुवं यस्वात्मनीदं निजमाययार्पितं क्वचिद् विभातं क्वचिदतिरोहितं अविद्धदृक्षाक्षुभयं तदेक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमितेषु कृष्णो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीद् गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर् जन्तुः पुनः कोऽर्हति गन्तुमीरुतम् यथा नटस्याकृतभिर्विचेष्टितो दुरत्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्तलोकव्रतमव्रणम्बरे भूतात्मभूतासु हृदः समे गतिः न विद्यते यस्य च जन्म कर्म वा न नाम रूपे गुणदोष एव वा तथापि लोकाप्ययसंभवायः स्वमायया तानुनकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोररूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्मेण विपस्थिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृते नमः सर्वेन्द्रियगुणदृष्टे सर्वप्रत्ययहेतवे अशताच्छाय युक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारचिन्नाच्चिदूष्मपाय तत्सोऽभिविस्फूर्जितमानसाय नष्कर्मभावेन विवर्जितागमस् स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय स्वांसेन सर्वतनुभृन्मनसे प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्तिर्दुष्प्राप्रणाय गुणसङ्गविवर्जिताय मुक्ताभिस्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिशूरात्यविदेहमव्ययं करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्धं वाचन्ति ये वै भगवत्प्रपन्न अद्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्न तमक्षरं ब्रह्म परं परेशम् अव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरं मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा
वेदालोकश्चराचरा नामरूपविभेदेन फलव्याचकलया कृता यथार्चिषुग्ने सवितुर्गभस्तयो निर्यान्ति संयान्तसकृत्सरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गा सवेन देवासुरमत्यतिङ्गा न स्त्री न षण्ढो न पुमान जन्तुः नायं गुणः कर्म न च सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुया किम् अन्तर्बहिश्चावृतये भयून्या इच्छामि कालेन नयस्य विपल्लवस्तस्यात्मलोकावरुणस्य मोक्षम् सोऽहं विश्वसृजं विश्वं विश्ववेदसां विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं न प्रपश्यन्ति योगेशं तं नतोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिरधिगुणाय प्रपन्नपालाय दुरन्तशक्तये करीन्द्रियाणामयवाप्यवर्तमने नायं वेद समात्मानं यच्छक्त्याहं धिया हतं तं दुरत्ययमाहात्म्यं भवन्तमितोऽस्म्यहं। श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गविधाभिमाना नैते यतो वससपुर्निखिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासीत् तं तत्पदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयेशः संस्तुवभिः छन्दोमयेन गरुडेन समुह्यमानश्चक्रायुधो मध्यगमदासु यतो गजेन्द्र सोऽन्तः सरस्सुरबलेन गृहीतार्तो दृष्ट्वा गरुत्तमतिहरिं जघ उत्पातचक्रम् उच्छित्तसाम्बुजकरं गिरमाह कृच्छ्रान् नारायणोऽखिलगुरो भगवन्नमस्ते तं वीक्ष पीडतमजः सहसावतीर्य सग्राहमासु सरसा कृपयोज्जहार ग्राहाद्विपाटितमुखाद्धरिणा गजेन्द्रं सम्पश्यतां हरिरमुमुच दुस्त्रियाणाम्। श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्युशिक्षितां। गजेन्द्र उवाच नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माश्च परस्तं प्रपद्ये स्वयं भुवं यस्वात्मनीदं निजमाययार्पितं क्वचिद् विभातं क्वचिदतिरोहितम् अविद्धदृक्षाक्षुभयं तदेक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमितेषु कृष्णो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीद् गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर् जन्तुः पुनः कोऽर्हति गन्तुमीरुतं यथा नटस्याकृतभिर्विचेष्टितो दुरत्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्तलोकव्रतमव्रणम्बरे भूतात्मभूतासुहृदः समे गतिः न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवायः स्वमाययातानुनकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोररूपाय नमः आश्चर्यकर्मणे
नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्मेण विपस्थिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृते नमः सर्वेन्द्रियगुणदृष्टे सर्वप्रत्ययहेतवे अशताच्छाय युक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारचिन्नाच्चिदूष्मपाय तत्सोऽभिविस्फूर्जितमानसाय नष्कर्म भावेन विवर्जितागमस् स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय स्वांसेन सर्वतनुभृन्मनसे प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्तिर्दुष्प्राप्रणाय गुणसङ्गविवर्जिताय मुक्ताभिस्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिशूरात्यविदेहमव्ययम् करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्धं वाचन्ति ये वै भगवत्प्रपन्न अद्यद्भुतं तच्चरितं सुमङ्गलं गायन्ते आनन्दसमुद्रमग्न तमक्षरं ब्रह्म परं परेशम् अव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरं मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदालोकश्चराचरा नामरूपविभेदेन फलव्या च कलया कृता यथार्चिषुग्ने सवितुर्गभस्तयो निर्यान्ति संयान्तसकृत्सरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गा सवेन देवासुरमत्यतिङ्गा न स्त्री न षण्ढो न पुमान जन्तुः नायं गुणः कर्म न च सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुया किम् अन्तर्बहिश्चावृतये भयून्या इच्छामि कालेन नयस्य विपल्लवस् तस्यात्मलोकावरुणस्य मोक्षम् सोऽहं विश्वसृजं विश्वं विश्ववेदसां विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं न प्रपश्यन्ति योगेशं तं नतोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिरधिगुणाय प्रपन्नपालाय दुरन्तशक्तये करीन्द्रियाणामयवाप्यवर्तमने नायं वेद समात्मानं यच्छक्त्याहं धिया हतं तं दुरत्ययमाहात्म्यं भवन्तमितोऽस्म्यहम् श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गविधाभिमाना नैते यतोपससपुर्निखिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासीत् तं तत्पदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयेशः संस्तुवभिः
छन्दोमयेन गरुडेन समुह्यमानश्चक्रायुधो मध्यगमदासु यतो गजेन्द्र सोऽन्तः सरस्सुरबलेन गृहीतार्तो दृष्ट्वा गरुत्तमतिहरिं जघ उत्पातचक्रम् उच्छित्तसाम्बुजकरं गिरमाह कृच्छ्रान् नारायणोऽखिलगुरु भगवन्नमस्ते तं वीक्ष्य पीडतमजः सहसावतीर्य सग्राहमाशु सरसा कृपयोज्जहार ग्राहाद्विपाटितमुखाद्धरिणा गजेन्द्रं सम्पश्यतां हरिरमुमुच दुस्त्रियाणाम्। श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्युशिक्षितां। गजेन्द्र उवाच नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माश्च परस्तं प्रपद्ये स्वयं भुवं यस्वात्मनीदं निजमाययार्पितं क्वचिद्विभातं क्वचिदतिरोहितम् अविद्धदृक्षाक्षुभयं तदेक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमितेषु कृष्णो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीद्गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरुतं यथा नटस्याकृतभिर्विचेष्टितो दुरत्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्तलोकव्रतमव्रणम्बरे भूतात्मभूतासु हृदः समे गतिः न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवायः स्वमायया तानुनकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोररूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्मेण विपस्थिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृते नमः सर्वेन्द्रियगुणदृष्टे सर्वप्रत्ययहेतवे अशताच्छाय युक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारचिन्नाच्चिदूष्मपाय तत्सोऽभिविस्फूर्जितमानसाय नष्कर्मभावेन विवर्जितागमस् स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय स्वांसेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्तिर्दुष्प्राप्रणाय गुणसङ्गविवर्जिताय मुक्ताभिस्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तकामा भजन्त इष्टां गतिमाप्नुवन्ति
किं त्वाशिशोरात्यविदेहमव्ययम् करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्धम् वाचन्ति ये वै भगवत्प्रपन्न अद्यद्भुतं तच्चरितं सुमङ्गलं गायन्ते आनन्दसमुद्रमग्ना तमक्षरं ब्रह्म परं परेशम् अव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरं मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकश्चराचरा नामरूपविभेदेन फलव्या च कलया कृता यथार्चिषुग्ने सवितुर्गभस्तयो निर्यान्ति संयान्तसकृत्सरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गा सवेन देवासुरमत्यतिङ्गा न स्त्री न षण्ढो न पुमान जन्तुः नायं गुणः कर्म न च सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुया किम् अन्तर्बहिश्चावृतये भयून्या इच्छामि कालेन लयस्य विपल्लवस्तस्यात्मलोकावरुणस्य मोक्षम् सोऽहं विश्वसृजं विश्वं विश्ववेदसां विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं न प्रपश्यन्ति योगेशं तं नतोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिरधिगुणाय प्रपन्नपालाय दुरन्तशक्तये करीन्द्रियाणामयवाप्यवर्तमने नायं वेद समात्मानं यच्छक्त्याहं धिया हतं तं दुरत्ययमाहात्म्यं भवन्तमितोऽस्म्यहम् श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गविधाभिमाना नैते यतोपससपुर्निखिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासीत् तं तत्पदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयेशः संस्तुवभिः छन्दोमयेन गरुडेन समुह्यमानश्चक्रायुधो मध्यगमदासु यतो गजेन्द्र सोऽन्तः सरस्सुरबलेन गृहीतार्तो दृष्ट्वा गरुत्तमतिहरिं चख उत्पातचक्रम् उच्छित्तसाम्बुजकरं गिरमाह कृच्छान् नारायणोऽखिलगुरो भगवन्नमस्ते तं वीक्ष्य पीडदमजः सहसावतीर्य सग्राहमासु सरसा कृपयोज्जहार ग्राहाद्विपाटितमुखाद्धरिणा गजेन्द्रं सम्पश्यतां हरिरमुमुच दुस्त्रियाणाम् श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्युशिक्षितां गजेन्द्र उवाच नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माश्च परस्तं प्रपद्ये स्वयं भुवं यस्वात्मनीदं निजमाययार्पितं क्वचिद् विभातं क्वचिदतिरोहितम् अविद्धदृक्षाक्षुभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमितेषु कृष्णो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीद्गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर् जन्तुः पुनः कोऽर्हति गन्तुमीरुतं यथा नटस्याकृतभिर्विचेष्टितो दुरत्ययानुक्रमणः समावतु
दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्तलोकव्रतमव्रणम्बरे भूतात्मभूतासुहृदः समे गतिः न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवायः स्वमायया तानुनकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोररूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्मेण विपस्थिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृते नमः सर्वेन्द्रियगुणदृष्टे सर्वप्रत्ययहेतवे असताच्छाय युक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारचिन्नाच्चिदूष्मपाय तत्सोभिविस्फूर्जितमानसाय नष्कर्म भावेन विवर्जितागमस् स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय स्वांसेन सर्वतनुभृन्मनसे प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्तिर्दुष्प्राप्रणाय गुणसङ्गविवर्जिताय मुक्ताभिस्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिशूरात्यविदेहमव्ययम् करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं वाचन्ति ये वै भगवत्प्रपन्न अद्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्न तमक्षरं ब्रह्म परं परेशम् अव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरं मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदालोकश्चराचरा नामरूपविभेदेन फलव्याचकलया कृता यथार्चिषुग्ने सवितुर्गभस्तयो निर्यान्ति संयान्तसकृत्सरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गा सवेन देवासुरमत्यतिङ्गा न स्त्री न षण्ढो न पुमान जन्तुः नायं गुणः कर्म न च सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुया किम् अन्तर्बहिश्चावृतये भयून्या इच्छामि कालेन न यस्य विपल्लवस् तस्यात्मलोकावरुणस्य मोक्षम् सोऽहं विश्वसृजं विश्वं विश्ववेदसां विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं न प्रपश्यन्ति योगेशं तं नतोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिरधिगुणाय प्रपन्नपालाय दुरन्तशक्तये करीन्द्रियाणामयवाप्यवर्तमने
नायं वेद स्वमात्मानं यच्छक्त्याहं धिया हतं तं दुरत्ययमाहात्म्यं भवन्तमितोऽस्म्यहं। श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गविधाभिमाना नैते यतो वससपुर्निखिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासीत्। तं तत्पदार्थमुपलभ्य जगन्निवासः स्तोत्रं निसम्मदिविजयेशः संस्तुवभिः छन्दोमयेन गरुडेन समुह्यमानश्चक्रायुधो मध्यगमदासु यतो गजेन्द्र सोऽन्तः सरस्सुरबलेन गृहीतार्तो दृष्ट्वा गरुत्तमतिहरिं जघ उत्पातचक्रम् उच्छित्तसाम्बुजकरं गिरमाह कृच्छस्यान् नारायणोऽखिलगुरु भगवन्नमस्ते। तं वीक्ष पीडतमजः सहसावतीर्य सग्राहमासु सरसा कृपयोज्जहार ग्राहाद्विपाटितमुखाद्धरिणा गजेन्द्रं सम्पश्यतां हरिरमुमुच दुस्त्रियाणाम्। श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्युशिक्षितं। गजेन्द्र उवाच नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माश्च परस्तं प्रपद्ये स्वयं भुवं यस्वात्मनीदं निजमाययार्पितं क्वचिद् विभातं क्वचिदतिरोहितं अविद्धदृक्षाक्षुभयं तदेक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमितेषु कृष्णो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीद् गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरुतं यथा नटस्याकृतभिर्विचेष्टितो दुरत्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्तलोकव्रतमव्रणम्बरे भूतात्मभूतासु हृदः समे गतिः न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवायः स्वमायया तानुनकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोररूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्मेण विपस्थिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृते नमः सर्वेन्द्रियगुणदृष्टे सर्वप्रत्ययहेतवे अशताच्छाय युक्ताय सदाभासाय ते नमः नमो नमस्ते खिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारचिन्नाच्चिदूष्मपाय तत्सोभिविस्फूर्जितमानसाय निष्कर्मभावेन विवर्जितागमस् स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्नपशुपाशविमोक्षणाय
मुक्ताय भूरि करुणाय नमोलयाय स्वांसेन सर्वतनुभृन्मनसे प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्तिर्दुष्प्राप्रणाय गुणसङ्गविवर्जिताय मुक्ताभिस्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिशूरात्यविदेहमव्ययम् करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्धं वाचन्ति ये वै भगवत्प्रपन्न अद्यद्भुतं तच्चरितं सुमङ्गलं गायन्ते आनन्दसमुद्रमग्न तमक्षरं ब्रह्म परं परेशम् अव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरं मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदालोकश्चराचरा नामरूपविभेदेन फलव्याचकलया कृता यथार्चिषुग्ने सवितुर्गभस्तयो निर्यान्ति संयान्तसकृत्सरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गा सवेन देवासुरमत्यतिङ्गा न स्त्री न षण्ढो न पुमान जन्तुः नायं गुणः कर्म न च सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुया किम् अन्तर्बहिश्चावृतये भयून्या इच्छामि कालेन नयस्य विपल्लवस्तस्यात्मलोकावरुणस्य मोक्षम् सोऽहं विश्वसृजं विश्वं विश्ववेदसां विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं न प्रपश्यन्ति योगेशं तं नतोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिरधिगुणाय प्रपन्नपालाय दुरन्तशक्तये करीन्द्रियाणामयवाप्यवर्तमने नायं वेद समात्मानं यच्छक्त्याहं धिया हतं तं दुरत्ययमाहात्म्यं भवन्तमितोऽस्म्यहम् श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गविधाभिमाना नैते यतोपससपुर्निखिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासीत् तं तत्पदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयेशः संस्तुवभिः छन्दोमयेन गरुडेन समुह्यमानश्चक्रायुधो मध्यगमदासु यतो गजेन्द्र सोऽन्तः सरस्सुरबलेन गृहीतार्तो दृष्ट्वा गरुत्तमतिहरिं जघ उत्पातचक्रम् उच्छित्तसाम्बुजकरं गिरमाह कृच्छ्रान् नारायणोऽखिलगुरो भगवन्नमस्ते तं वीक्ष्य पीडतमजः सहसावतीर्य सग्राहमासु सरसा कृपयोज्जहार ग्राहाद्विपाटितमुखाद्धरिणा गजेन्द्रं सम्पश्यतां हरिरमुमुच दुस्त्रियाणाम् श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्युशिक्षितां गजेन्द्र उवाच नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माश्च परस्तं प्रपद्ये स्वयं भुवं यस्वात्मनीदं निजमाययार्पितं क्वचिद् विभातं क्वचित् अतिरोहितं
अविद्धदृक्षाक्षुभयं तदेक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमितेषु कृष्णो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीद्गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरुतं यथा नटस्याकृतभिर्विचेष्टितो दुरत्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्तलोकव्रतमव्रणम्बरे भूतात्मभूतासुहृदः समे गतिः न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवायः स्वमायया तानुनकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोररूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्मेण विपस्थिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृते नमः सर्वेन्द्रियगुणदृष्टे सर्वप्रत्ययहेतवे अशताच्छाय युक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारचिन्नाच्चिदूष्मपाय तत्सोभिविस्फूर्जितमानसाय नष्कर्मभावेन विवर्जितागमस् स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरिकरुणाय नमोलयाय स्वांसेन सर्वतनुभृन्मनसे प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्तिर्दुष्प्राप्रणाय गुणसङ्गविवर्जिताय मुक्ताभिस्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिशूरात्यविदेहमव्ययम् करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्धम् वाचन्ति ये वै भगवत्प्रपन्न अद्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्न तमक्षरं ब्रह्म परं परेशम् अव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरं मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकश्चराचरा नामरूपविभेदेन फलव्या च कलया कृता यथार्चिषुग्ने सवितुर्गभस्तयो निर्यान्ति संयान्तसकृत्सरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गा सवेन देवासुरमत्यतिङ्गा न स्त्री न षण्ढो न पुमान जन्तुः नायं गुणः कर्म न च सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुया किम् अन्तर्बहिश्चावृतये भयून्या इच्छामि कालेन न यस्य विपल्लवस्
तस्यात्मलोकावरुणस्य मोक्षं सोऽहं विश्वसृजं विश्वं विश्ववेदसां विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं न प्रपश्यन्ते योगेशं तं नतोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिरधिगुणाय प्रपन्नपालाय दुरन्तशक्तये करीन्द्रियाणामयवाप्यवर्तमने नायं वेद समात्मानं यच्छक्त्याहं धिया हतं तं दुरत्ययमाहात्म्यं भवन्तमितोऽस्म्यहम्। श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गविधाभिमाना नैते यतोपससपुर्निखिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासीत् तं तत्पदार्थमुपलभ्य जगन्निवासः स्तोत्रं निसम्मदिविजयेशः संस्तुवभिः छन्दोमयेन गरुडेन समुह्यमानश्चक्रायुधो मध्यगमदासु यतो गजेन्द्र सोऽन्तः सरस्सुरबलेन गृहीतार्तो दृष्ट्वा गरुत्तमतिहरिं जघ उत्पातचक्रम् उच्छित्तसाम्बुजकरं गिरमाह कृच्छान् नारायणोऽखिलगुरो भगवन्नमस्ते तं वीक्ष पीडतमजः सहसावतीर्य सग्राहमासु सरसा कृपयोज्जहार ग्राहाद्विपाटितमुखाद्धरणा गजेन्द्रं सम्पश्यतां हरिरमुमुच दुस्त्रियाणाम्। श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्युशिक्षितां। गजेन्द्र उवाच नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माश्च परस्तं प्रपद्ये स्वयं भुवं यस्वात्मनीदं निजमाययार्पितं क्वचिद्विभातं क्वचिदतिरोहितं अविद्धदृक्षाक्षुभयं तदेक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमितेषु कृष्णो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीद्गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरुतं यथा नटस्याकृतभिर्विचेष्टितो दुरत्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्तलोकव्रतमव्रणम्बरे भूतात्मभूतासुहृदः समे गतिः न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवायः स्वमायया तानुनकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोररूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्मेण विपस्थिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृते नमः सर्वेन्द्रियगुणदृष्टे सर्वप्रत्ययहेतवे
अशताच्छाययुक्ताय सदाभासाय ते नमः। नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारचिन्नाच्चिदूष्मपाय तत्सोभिविस्फूर्जितमानसाय नष्कर्म भावेन विवर्जितागमस् स्वयं प्रकाशाय नमस्करोमि। मादृक्प्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय स्वांसेन सर्वतनुभृन्मनसे प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते। आत्मात्मजाप्तगृहवित्तजनेषु शक्तिर्दुष्प्राप्रणाय गुणसङ्गविवर्जिताय मुक्ताभिस्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय। यं धर्मकामार्थविमुक्तकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिशूरात्यविदेहमव्ययम् करोतु मे दभ्रदयो विमोक्षणम्। एकान्तिनो यस्य न कञ्चनार्धम् वाचन्ति ये वै भगवत्प्रपन्ना अद्यद्भुतं तच्चरितं सुमङ्गलं गायन्ते आनन्दसमुद्रमग्ना तमक्षरं ब्रह्म परं परेशम् अव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरं मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदालोकश्चराचरा नामरूपविभेदेन फलव्या च कलया कृता यथार्चिषुग्ने सवितुर्गभस्तयो निर्यान्ति संयान्तसकृत्सरुचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गा सवेन देवासुरमत्यतिङ्गा न स्त्री न षण्ढो न पुमान जन्तुः नायं गुणः कर्म न च सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुया किम् अन्तर्बहिश्चावृतये भयून्या इच्छामि कालेन न यस्य विपल्लवस् तस्यात्मलोकावरुणस्य मोक्षम् सोऽहं विश्वसृजं विश्वं विश्ववेदसां विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं न प्रपश्यन्ति योगेशं तं नतोऽस्म्यहम्। नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिरधिगुणाय प्रपन्नपालाय दुरन्तशक्तये करीन्द्रियाणामयवाप्यवर्तमने नायं वेद समात्मानं यच्छक्त्याहं धिया हतं तं दुरत्ययमाहात्म्यं भवन्तमितोऽस्म्यहम्। श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गविधाभिमाना नैते यतो वससपुर्निखिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासीत् तं तत्पदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयेशः संस्तुवभिः छन्दोमयेन गरुडेन समुह्यमानस् चक्रायुधो मध्यगमदासु यतो गजेन्द्र सोऽन्तः सरस्सुरबलेन गृहीतार्तो दृष्ट्वा गरुत्तमतिहरिं जघ उत्पातचक्रम् उच्छित्तसाम्बुजकरं गिरमाह कृच्छान् नारायणोऽखिलगुरो भगवन्नमस्ते तं वीक्ष पीडतमजः सहसावतीर्य सग्राहमासु सरसा कृपयोज्जहार ग्राहाद्विपाटितमुखाद्धरणा गजेन्द्रं सम्पश्यतां हरिरमुमुच दुस्त्रियाणाम्। श्रीशुक उवाच एवं व्यवसितो बुद्ध्या
समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्युशिक्षितं। गजेन्द्र उवाच नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माश्च परस्तं प्रपद्ये स्वयं भुवं यस्वात्मनीदं निजमाययार्पितं क्वचिद् विभातं क्वचिदतिरोहितम् अविद्धदृक्षाक्षुभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमितेषु कृष्णो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीद् गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर् जन्तुः पुनः कोऽर्हति गन्तुमीरुतं यथा नटस्याकृतभिर्विचेष्टितो दुरत्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्तलोकव्रतमव्रणम्बरे भूतात्मभूतासु हृदः समे गतिः न विद्यते यस्य च जन्म कर्म वा न नाम रूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवायः स्वमाययातानुनकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोररूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्मेण विपस्थिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृते नमः सर्वेन्द्रियगुणदृष्टे सर्वप्रत्ययहेतवे असताच्छाय युक्ताय सदाभासाय ते नमः नमो नमस्ते खिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारचिन्नाच्चिदूष्मपाय तत्सोभिविस्फूर्जितमानसाय निष्कर्मभावेन विवर्जितागमस् स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्नपशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय स्वांसेन सर्वतनुभृन्मनसे प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्तिर्दुष्प्राप्रणाय गुणसङ्गविवर्जिताय मुक्ताभिस्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिशूरात्यविदेहमव्ययं करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्धं वाचन्ति ये वै भगवत्प्रपन्न अद्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्न तमक्षरं ब्रह्म परं परेशम् अव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरं मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदालोकश्चराचरा नामरूपविभेदेन फलव्या च कलया कृता यथार्चिषुग्ने सवितुर्गभस्तयो
निर्यान्ति संयान्तसकृत् सरुचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गा सवेन देवासुरमत्यतिङ्गा न स्त्री न षण्ढो न पुमान जन्तुः नायं गुणः कर्म न च सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुया किम् अन्तर्बहिश्चावृतये भयून्या इच्छामि कालेन न यस्य विपल्लवस्तस्यात्मलोकावरुणस्य मोक्षम् सोऽहं विश्वसृजं विश्वं विश्ववेदसां विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं न प्रपश्यन्ति योगेशं तं नतोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिरधिगुणाय प्रपन्नपालाय दुरन्तशक्तये करीन्द्रियाणामयवाप्यवर्तमने नायं वेद समात्मानं यच्छक्त्याहं धिया हतं तं दुरत्ययमाहात्म्यं भवन्तमितोऽस्म्यहम् श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गविधाभिमाना नैते यतोपससपुर्निखिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासीत् तं तत्पदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयेशः संस्तुवभिः छन्दोमयेन गरुडेन समुह्यमानश्चक्रायुधो मध्यगमदासु यतो गजेन्द्र सोऽन्तः सरस्सुरबलेन गृहीतार्तो दृष्ट्वा गरुत्तमतिहरिं जघ उत्पातचक्रम् उच्छित्तसाम्बुजकरं गिरमाह कृच्छ्रान् नारायणोऽखिलगुरो भगवन्नमस्ते तं वीक्ष्य पीडतमजः सहसावतीर्य सग्राहमाशु सरसा कृपयोज्जहार ग्राहाद्विपाटितमुखाद्धरिणा गजेन्द्रं सम्पश्यतां हरिरमुमुच दुस्त्रियाणाम्।